सत्याहिंसानुपालकस्य महात्मगान्धिवर्यस्य अद्य 75तमी पुण्यतिथिः। बापूवर्यस्य समाधौ राजघट्टे अनुष्ठास्यते सर्वधर्मप्रार्थनासभा। संसदः आयव्ययसङ्कल्पनासत्रं जनवरी मासस्य अन्तिमदिनाङ्कतः आयोजयिष्यते। ततः प्राक् अद्य प्रशासनेन सर्वदलीयं समुपवेशनं संसद्भवने समाकारितम्। फरवरी प्रथम भारतस्य G20 अध्यक्षतायाम् अद्य आरभते चण्डीगढे अन्ताराष्ट्रिय वित्तीय वास्तुकला कार्यसमूहस्य प्रथमम् उपवेशनं बहुपक्षीयान्ताराष्ट्रिय वित्तीय संस्थानां दृढतायै केन्द्रितं भविष्यति। संयुक्त राष्ट्र महासभायाः 77तमस्य सत्रस्य अध्यक्षः साबा कोरोसी त्रिदिनात्मिकीं यात्राम् उद्दिश्य भारतं समागतः। विदेशमन्त्रिणा डॉ एस जयशंकरेण समं प्रमुखेषु बहुपक्षीय क्षेत्रीय प्रकरणेषु चर्चां विधास्यति। लखनऊ नगरे आयोजिते 20-20 द्वन्द्वे भारतेन न्यूजीलैंड वृन्दं 6 क्रीडकैः पराभूतम्। एकाङ्केन शृङ्खला समानाङ्कत्वं प्राप्ता। देशे महिला क्रिकेट विश्वचषके जयमधिकृत्य उत्सवः। जयानन्तरं भारतीय क्रिकेट नियन्त्रक मण्डलेन भारतीय महिला क्रिकेट दलाय 5 कोटि रूप्यकाणां पुरस्कारराशेः घोषणा कृता। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपितुः महात्मगान्धिनः अद्य 75तमी पुण्यतिथिः अस्ति। 48-अधिक-1900 जनवरी मासस्य 30 दिनाङ्के एव नाथूराम गोडसेः गान्धिवर्यं गोलिकाप्रहारेण मारितवान् आसीत्। ध्यातव्यमस्ति महात्मनः पुण्यतिथिः प्रतिवर्षं शहीददिवसत्वेन आचर्यते। एतस्मिन् अवसरे बापोः समाधिस्थले राजघट्टे सर्वधर्मप्रार्थनासभायाः आयोजनं करिष्यते। भारतस्य स्वतन्त्रतासङ्ग्रामस्य प्रमुखनायकत्वेन ख्यातस्य गान्धिवर्यस्य विश्वस्मिन् अपि अहिंसायाः शक्तिः प्रदर्शिता। अथ च अहिंसा परमो धर्मः इत्येषः तदीयः सन्देशः सर्वत्र प्रसिद्धः अस्ति। संसदः आयव्ययसङ्कल्पनासत्रं जनवरी मासस्य अन्तिमदिनाङ्कतः आयोजयिष्यते। ततः प्राक् अद्य प्रशासनेन सर्वदलीयं समुपवेशनं संसद्भवने समाकारितम् अस्ति। अत्रोपवेशने विपक्षिदलस्य नेतारः सम्मिलिताः भविष्यन्ति। मन्त्रणायाः उद्देश्यं विपक्षिदलेन समं प्रमुखप्रकरणेषु संवादं कृत्वा संसदः कार्याचरणस्य सुचारुतया सञ्चालनमस्ति। अवधेयं यत् संसदः सत्रात् प्राक् एतादृशम् उपवेशनं सदैव समायोज्यते। सत्रात् प्राक् श्वः प्रशासनपक्षतः संसदि आर्थिकसर्वेक्षणप्रतिवेदनं प्रस्तोष्यते। ततः परं फरवरी मासस्य आद्ये दिनाङ्के आगामिवर्षाय देशस्य वित्तसङ्कल्पपत्रं प्रस्तोष्यते। प्रतिवर्षानुगुणम् अस्मिन् वर्षे अपि वित्तसङ्कल्पसत्रं भागद्वये आयोजयिष्यते। नवदिल्ल्याः ऐतिहासिके विजयचत्वरे बीटिंग द रिट्रीट इति अवसानसमारोहस्य आयोजनेन सह 4 दिवसीय गणतन्त्रदिवससमारोहः समाप्तः। राष्ट्रपतिः अथ च सशस्त्रसैन्यबलानां सर्वोच्चसमादेष्ट्री द्रौपदी मुर्मू, प्रधानमन्त्री नरेन्द्र मोदी, रक्षामन्त्री राजनाथसिंहः च समारोहे समुपस्थिताः आसन्। अस्मिन् समारोहे शास्त्रीयरागेषु आधारिताः भारतीयसङ्गीतध्वनयः प्रस्तुताः। सैन्यबलस्य, नौसैन्यबलस्य, वायुसैन्यबलस्य च राज्यारक्षिबलस्य, केन्द्रीयारक्षिबलस्य च वाद्यवृन्दानि 39 मितान् मनोमोहकान् सङ्गीतध्वनीन् प्रस्तुतवन्तः। ध्यातव्यमस्ति यत् समारोहस्य प्रारम्भः अग्निवीरस्य सङ्गीतध्वनिना जातः। एतदनन्तरम् अल्मोड़ा, केदारनाथ, संगम, क्वीन ऑफ सतपुड़ा, भागीरथी, कोंकण सुंदरी प्रभृति ध्वनीनां प्रस्तुतिः अभवत्। भारतीय सैन्यबलानां वृन्दैः अत्रावसरे विविधाः सुन्दररचनाः प्रस्तुताः। समापनं च सारे जहां से अच्छा इति संगीतध्वनिना सह अभूत्।
भारतस्य G20 अध्यक्षतायाम् अद्य श्वः च चण्डीगढे अन्ताराष्ट्रिय वित्तीय वास्तुकला कार्यसमूहस्य प्रथमम् उपवेशनं भविष्यति। चण्डीगढ प्रशासनेन 20 देशीयानां प्रतिनिधीनां स्वागतार्थं विशिष्टा सज्जा कृता। यात्रावसरे एतान् सदस्यान् रॉक गार्डन, सुखना लेक, कैपिटल कॉम्प्लेक्स प्रभृतीनि नगरस्य प्रसिद्धस्थलानि अपि प्रदर्शिष्यन्ते। Debt is always a big part of the agenda of this working group, the IFA working group, and especially with the pandemic, the debt distress has got aggravated. Under the Indian presidency, there will be a comprehensive look at the global debt situation and a report. The idea is to bring out a report to see what has worked, what has not worked, how it can be improved. चण्डीगढे अन्ताराष्ट्रिय वित्तीय वास्तुकला कार्यसमूहस्य प्रथमोपवेशनात् पूर्वम् आर्थिककार्यविभागेन एतस्य उपवेशनस्य विषये पत्रकाराः सूचिताः। विभागेन कथितं यत् विभिन्नदेशानां ऋणसमाधानं कार्यसूचेः कश्चन महत्त्वपूर्णः अंशः अस्ति। आर्थिककार्यविभागः उपवेशने भारतस्य प्राथमिकताः प्रकाशयन् उक्तवान् यत् उपवेशनानि एतानि बहुपक्षीयानाम् अन्ताराष्ट्रिय वित्तीय संस्थानानां च दृढतायै मार्गान्वेषणार्थं केन्द्रितानि भविष्यन्ति। Some of our priorities, as I said, one is debt. Debt is a major item on the agenda. Then we have how multilateral development banks and international financial institutions can be made stronger to meet the funding needs of the challenges of the 21st century, like pandemics and climate change, because development financing is a big issue that is handled by multilateral development banks. But at the same time, now where will the money come from? How will poor countries address the challenges they face from climate change and so on? So how to make multilateral development banks stronger to be able to meet these financing requirements? संयुक्त राष्ट्र महासभायाः 77तमस्य सत्रस्य अध्यक्षः साबा कोरोसी त्रिदिनात्मिकीं यात्राम् उद्दिश्य गतदिने भारतं समागतः। गतवर्षे सितंबरे पदभारग्रहणानन्तरं कस्यापि देशस्य तदीया एषा प्रथमा द्विपक्षीया यात्रा अस्ति। निजयात्रावधौ कोरोसी विदेशमन्त्रिणा डॉ एस जयशंकरेण समं प्रमुखेषु बहुपक्षीयक्षेत्रीयप्रकरणेषु चर्चां विधास्यति। तत्रैव संयुक्तराष्ट्रमहासभायाः अध्यक्षत्वेन तेन स्वीयप्राथमिकताः निर्धारिताः सन्ति, येषु संयुक्तराष्ट्रघोषणापत्रस्य मूलसिद्धान्तेषु दृढतापालनं, संस्थायाः सततरूपान्तरणे महत्त्वपूर्णप्रगतिं, निर्णयप्रक्रियायां विज्ञानस्य भूमिकावर्धनं, जगति शान्तिसन्धारणार्थं भ्रातृत्वभावनायाः प्रोत्साहनादिप्राथमिकताः समाविष्टाः सन्ति। अवधेयं यत् कोरोसी नीत्यायोगस्य वरिष्ठैः अधिकारिभिः अथ भारतस्य G20 समूहस्य अध्यक्षीयदलेन समम् अपि चर्चां करिष्यति। ओडिशायाः स्वास्थ्यमन्त्री नबा किशोरदासः भुवनेश्वरस्थे एकस्मिन् प्रशासनेतरचिकित्सालये निधनं गतः। गतदिने तमालक्ष्य दुरापादितम् आक्रमणानन्तरं सः चिकित्सालये प्रवेशितः आसीत्। अवधेयं यत् झारसुगुडा जनपदस्य ब्रजराजनगरे एकस्मिन् कार्यक्रमावधौ सुरक्षायां नियुक्तेन आरक्षिसहायकेन तम् आलक्ष्य गोलिकाप्रहारः कृतः आसीत्। आरक्षिबलेन दुर्घटनास्थले एव सः निगडितः। कारणान्वीक्षणं च प्रवर्तमानमस्ति। प्रधानमन्त्रिणा ओडिशा स्वास्थ्यमन्त्रिणः निधनमालक्ष्य शोकः प्रकटितः। ट्वीट सन्देशे तेन कथितं यत् राज्यप्रशासने मन्त्रित्वेन नियुक्तस्य श्री नाबा किशोर दासस्य दुर्भाग्यपूर्णं निधनमालक्ष्य दुःखितः अस्मि। तदीयपरिवारं प्रति मदीयाः संवेदनाः। ओम शान्तिः। प्रधानमंत्री नरेंद्र मोदी गतदिने प्रसारिते मन की बात कार्यक्रमे पद्म पुरस्कार विजेतॄणाम् उल्लेखम् अकरोत्। सः उक्तवान् यत् प्रचारस्य चाकचक्यात् अतिदूरं स्थितानां निस्वार्थसेवाभावनया कार्यरतानां सम्माननेन देशः स्वयं गौरवान्वितः भवति। पद्म पुरस्कार पाने वाले अनेक लोग
हमारे बीच के वो साथी हैं जिन्होंने हमेशा देश को सर्वोपरि रखा, राष्ट्र प्रथम के सिद्धांत के लिए अपना जीवन समर्पित कर दिया। वो सेवा भाव से अपने काम में लगे रहे और इसके लिए उन्हें कभी किसी पुरस्कार की आशा नहीं की। वो जिनके लिए काम कर रहे हैं उनके चेहरे का संतोष ही उनके लिए सबसे बड़ा अवार्ड है। ऐसे समर्पित लोगों को सम्मानित करके हम देशवासियों का गौरव बढ़ा है। प्रधानमन्त्रिणा 20 देशसमूहैः सम्बद्धेषु आयोजनेषु मिलेट्स् धान्येन निर्मितस्य स्वादिष्टभोजनस्य परिवेषणे प्रसन्नता अभिव्यक्ता। एतेषु व्यञ्जनेषु बाजराकृशरः, पोहाखाद्यं, पायसं, रोटिका च, रागीनिर्मितं पायसं, पूरिका, डोसाखाद्यं च सम्मिलितमस्ति। श्रीमोदी उक्तवान् यत् एतेषु आयोजनेषु स्वास्थ्यकरस्य पेयस्य अथ च नूडल्स् खाद्यस्य अपि परिवेषणं क्रियमाणमस्ति। दिवस और हमारे विभिन्न तरह के मोटे अनाजों मिलेट्स में क्या कॉमन है, तो आप सोचेंगे ये भी क्या तुलना हुई। अगर मैं आपसे कहूं कि दोनों में काफी कुछ कॉमन है तो आप हैरान हो जाएंगे। दरअसल संयुक्त राष्ट्र ने इंटरनेशनल योगा डे और इंटरनेशनल ईयर ऑफ मिलेट्स दोनों का ही निर्णय भारत के प्रस्ताव के बाद लिया है। दूसरी बात ये कि योग भी स्वास्थ्य से जुड़ा है और मिलेट्स भी सेहत में महत्वपूर्ण भूमिका निभाता है। तीसरी बात और महत्वपूर्ण है, दोनों ही अभियानों में जन भागीदारी की वजह से क्रांति आ रही है। त्रिपुरा विधानसभा निर्वाचनेभ्यः नामाङ्कनपत्र प्रपूरणाय अद्य अन्तिमं दिनमस्ति। राज्यस्य मुख्य निर्वाचनाधिकारी किरणः गिट्टे गतदिने अगरतलायां निर्वाचनसम्बद्धाः सज्जताः समीक्षितवान्। ध्येयं यत् त्रिपुरा विधानसभायाः आहत्य 6 आसनेभ्यः एकस्मिन्नेव चरणे फरवरी मासस्य 16 दिनाङ्के मतदानम् आयोजयिष्यते। भारतस्य 19 महिला क्रिकेट दलेन 20-20 विश्वचषकस्पर्धा विजिता। दक्षिणाफ्रीकादेशे अनुवर्तिते निर्णायकचक्रीये द्वन्द्वे भारतेन इंग्लैण्डवृन्दं 7 क्रीडकानां हानिपुरस्सरं पराभूतम्। त्रिषा गोंगाडी 24 धावनाङ्कान् अथ दलनायिका शैफाली वर्मा 15 धावनाङ्कान् अर्जितवती। अन्तिमं यावत् खेलन्ती सौम्या तिवारी अपि 24 धावनाङ्कान् समर्जितवती। प्रथमं क्रीडता इंग्लैण्ड दलेन 18 क्षेपचक्रेषु सकलदलस्य हानिपुरस्सरं 68 धावनाङ्काः अर्जिताः। जयानन्तरं भारतीय क्रिकेट नियन्त्रकमण्डलेन भारतीय महिला क्रिकेट दलाय 5 कोटि रूप्यकाणां पुरस्कारराशेः घोषणा कृता अस्ति। प्रधानमन्त्री नरेन्द्र मोदी महिला अंडर-19 क्रिकेट दलाय शुभकामनाः प्रदत्तवान्। ट्वीट सन्देशे तेन लिखितं यत् अंडर-19 20-20 विश्वचषके विशेष विजयमवलम्ब्य भारतीयदलाय वर्धापनानि। दलेन सुष्ठु क्रीडा प्रदर्शनं कृतम्। दलस्य एषा सफलता अनेकान् क्रिकेट क्रीडकान् सम्प्रेरयिष्यति। भविष्यति काले प्रयासमवलम्ब्य दलाय शुभकामनाः। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।